ஆன்மீகம் ஆனந்தம் சேனலுக்கு உங்களை அன்போடு வரவேற்கிறேன். ஆதிசங்கரர் அருளிய சௌந்தரிய லகரியில் 71வது ஸ்லோகத்திலிருந்து 80வது ஸ்லோகம் வரை இந்த பதிவில் நாம் பார்க்கலாம். ஸ்ரீ குருப்யோ நமஹ. நகாநாமுத்யோதைஹி நவநளினராகம் விகசதாம் கராணாம் தே காந்திம் கதய கதயாமக்கதமுமீம் கயாச்சித்வா சாம்யம் பஜது கலயா ஹந்த கமலம் யதி க்ரீடல்லக்ஷ்மீ சரணதலலாக்ஷாரசச்சனம் समं देवि स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं न खेदं हरतु सततं प्रस्नुतमुखं यदालोक्य आशङ्काकुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन जडिति अमोते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्मात् अविदितवधूसङ्गरसिकौ कुमारावद्यापि द्विरदवदनक्रौञ्चदलनौ वहत्यम्बस्तम्बे रमदनुजकुम्भप्रकृतिभिः समारब्धां मुक्तामणिभिरमलां हारलतिकां कुचाभोगो बिम्बाधररुचिभिरन्तःशबलितां प्रतापव्यामिश्रां पुरदमयुतुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानाम् अजनिकमनीयकवयिताम् हरक्रोधज्वाला बलिभिरवलीढेन वपुषा गभीरे तेनाभी सरसीकृतसङ्गो मनसि जः समुत्तस्थौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृतिशिवे कृशे मध्ये किञ्चिज्जननि तव यद्भाति सुधियां विमर्दात् अन्योन्यं कुचकलशयोरन्तर्गतं तनूभूतं व्योम प्रविशदिवनाभिं कुहरिणीं स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजो हुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेः गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्ते स्नारी तिलकशनकैर्तृप्यत इव चिरं ते मध्यस्य त्रिटिततटिनीतीरतरुणा समावस्तेस्तेम्नो भवतु कुशलं शैलतनये कुचौ सद्यस्विद्यत् तटघटितकूर्पासभिधुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयतां तव त्रातुं भङ्गात् अलमिति बलग्नं तनुभुवा त्रिधानद्धं देवी त्रिवलिलवलीवल्लिभिरिव। ॐ श्रीमात्रे नमः। हरिः ॐ। श्रीगुरुभ्यो नमः. ஹரிஹி ஓம். சௌந்தரிய லகரியில் 71 முதல் 80 வரையிலான ஸ்லோகங்களை இந்த பதிவில் நாம் தெரிந்து கொண்டோம். இது போன்ற ஸ்லோகங்களுக்கும் ஆன்மீக விஷயங்களுக்கும் மறக்காம நம்ம சேனலை சப்ஸ்கிரைப் பண்ணிக்கோங்க. நல்லதே நடக்கட்டும், நன்மையே பிறக்கட்டும். நன்றி, வணக்கம்.